परमात्मने नमः अथाष्टमोऽध्यायः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मन् किं कर्मपुरुषोत्तमः अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कुत्र मधुसूदन प्रयाणकाले च कथं ज्ञेयोसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावो ध्यात्ममुच्यते भाव करो विसर्ग कर्म संज्ञाताह आदि भूतं क्षरो भाव पुरुषस्य आदि देवतम आदि यज्ञोह देह वर अंतकाले च मामेवा स्मरन् मुक्त्वा कलेवरम प्रयाति समद्भावं याति नास्त्यत्र संशय यं यं वापि स्मरन् भावन् त्यजत्यन्ते कलेवरं तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयर्पेतमनो बुद्धिर्मा मे वैशिश्यसंशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अणूर्णीयं समनुस्मरेत्य सर्वस्य धातारम् अचिन्त्यरूपम् आदित्यवर्णन्तमस परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रूर्मध्यप्राणमावेश्य सम्यक् सतम परम परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यत् वीतरागा। यो वीतरागाः यद्यच्छन्तो तत्ते पदं संग्रहे प्रवक्षे। सर्वद्वारानि सर्वद्वाराणि संयम्य मनोरुद्धि निरुध्य च स्थितो योगधारुणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमान् गतिम् अनन्यचेतास्सतम् व्यो मां स्मरति नित्यशः तस्याहं सुलभ पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति मात्मानसंसिद्धिं परमान् गता अब्रह्मभुवन्नाल्लोकाम् पुनरावर्तिनो अर्जुनो मामुपित्य तू कौन्तेय पुनर्जन्मा न विद्यते सहस्र योगपर्यन्तं आर्यब्रोह्मणो विदूहू रात्रिं योगससंतां हि अव्यक्तादव्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वश पार्थ प्रभवत् गमे परस्तस्मास्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनाः सर्वेषु भूतेषु नश्यस्तु न विनश्यति अव्यक्तोक्षर इत्युक्तस्तमाहु परमान् गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस भक्त्या लभ्यस्तनन्यया यशान्तस्थानि भूतानि येन सर्वमिदन्ततम् यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यन्ति तं कालं वक्ष्यामि भरतर्शव अग्निर्ज्योतिरहशुक्लश् षण्मासावुत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णश्चन्मासा दक्षिणायणम् तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिः ते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अर्तेति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाध्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु